दृश्यते वा? आं महोदय। आं महोदय। सर्वे द्रष्टुं शक्नुवन्ति? अस्तु, किञ्चित् आं महोदय। प्रार्थनां कुर्मः वयम्। या पठामि संस्कृतं नित्यं पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् संस्कृतसाराय संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। गतदिने किं किं पठितवन्तः? ह्यः वयं किं पठितवन्तः? द्वितीया विभक्ति। द्वितीया विभक्ति। वाक्यं वदन्तु किञ्चित्। अतः रविवासरः अस्ति। हाँ, अद्य रविवासरः अस्ति। रविवासरे भवान् किं करोति वदतु? रविवासरे अहम् अध्ययनं गच्छति। अध्ययनं करोमि, कार्यालयं गच्छामि, महाविद्यालयं गच्छामि। सम्यक्। अग्रे रविवासरे पठितवन्तः वदन्तु। हरि ओम्। बालिका किं पश्यति? बालिका मेघं पश्यति। बहु समीचीनं। हाँ, एवं कञ्चित् स्वीकृत्य मनसि वाक्यानि निर्मान्तु। कः किं किं करोति? मित्रं किं किं करोति? मम मित्रं पाठं पठति। मम मित्रं क्रीडयति। क्रीडति। सम्यक्, समीचीनं। हाँ, अग्रे मम भ्राता दूरदर्शनं पश्यति। बहु सम्यक्। मम भ्राता दूरदर्शनं पश्यति। बहु सम्यक्। अग्रे सर्वे प्रयत्नं कुर्वन्तु। प्रथमेश कार्यालयं गच्छति। प्रथमेशः कार्यालयं गच्छति। सम्यक्। हाँ, मम मित्रं विद्यालयं गच्छति। विद्यालयः। हाँ, सम्यक्। विद्यालयं गच्छति। बहु समीचीनम्। अग्रे समाप्तम्। एतादृशं शीघ्रम्। एतदाधारेण भवन्तः निबन्धं लेखितुं शक्नुवन्ति। एतादृशं महत्त्वपूर्णं भागं वयं ह्यः पठितवन्तः। गतदिने वयं पठितवन्तः। अस्तु, तर्हि अत्र ध्येयमन्त्रः अस्ति। तत्र अस्ति पठामि संस्कृतं नित्यम् अस्ति खलु? अहं पठामि। किं पठामि? संस्कृतं पठामि। अहं वदामि, सदा वदामि। किं वदामि?
संस्कृतं वदामि। ध्यायामि अर्थात ध्यानं करोमि। किं ध्यायामि? तर्हि संस्कृतं ध्यायामि। कथं ध्यायामि? सम्यक् सम्यक् उत्तमतया इति अर्थः। वंदे अर्थात नमामि। कां नमामि? संस्कृत मातरं नमामि। पश्यतु अत्रापि सर्वत्र द्वितीया विभक्तिः अस्ति। स्पष्टम्? अग्रे एकनिमिषम्। अस्तु, तर्हि अधुना वयम् अद्य किञ्चित् भिन्नं पठामः। प्रतिदिनं भिन्नम् एव पठामः। अद्य टेन्स् वैस् अपि भिन्नं पठामः। अत्र एकवारं पश्यतु। अस्तु, अत्र अनन्या एषा एका बाला अस्ति, अर्थात बालिका अस्ति। सा अनन्तरं किं भविष्यति? अनन्या तरुणी भविष्यति। अधुना किमस्ति? वर्तमानकालः कः अस्ति? भविष्यकाले सा तरुणी भविष्यति। पश्यन्तु, अत्र अनन्या बाला अस्ति, अनन्या तरुणी भविष्यति। तर्हि अनन्या किं किं करिष्यति वदन्तु? अनन्या अत्र पश्यतु, अनन्या किं किं करोति इति चिन्तयामः। सम्प्रति अनन्या विद्यालयं न गच्छति, अनन्या क्रीडति, अनन्या धावति, अनन्या खादति। किं खादति? मोदकं खादति, पायसं खादति। वदन्तु किं किं खादति? अनन्या खादति। किं किं खादति? अनन्या भोजनं खादति। अनन्या भोजनं खादति। समीचीनम्। अनन्या फलं खादति। बहु सम्यक्। अनन्या फलं खादति। अग्रे? अनन्या अल्पाहारं खादति। सम्यक्। अनन्या अल्पाहारं खादति। अग्रे? अनन्या गच्छति। कुत्र कुत्र गच्छति इति वदन्तु? अनन्या विद्यालयं गच्छति। बहु सम्यक्। इतोपि? अनन्या विद्यालये गच्छति। विद्यालय न गच्छति, विद्यालयं। विद्यालयं। अनन्या विद्यालयं गच्छति। अग्रे? अनन्या मन्दिरं गच्छति। बहु सम्यक्। अनन्या मन्दिरं गच्छति। अनन्या उद्यानं गच्छति। बहु समीचीनम्। अनन्या उद्यानं गच्छति। उद्याने अनन्या उद्याने धावति, अनन्या मार्गे धावति, अनन्या उद्याने क्रीडति। एवं अनन्या लिखति। किं किं लिखति इति वदतु? अनन्या निबन्धं लिखति। अनन्या कवितां लिखति। बहु सम्यक्। अनन्या कवितां लिखति। बहु सम्यक्। अग्रे? अनन्या पाठं लिखति। बहु सम्यक्। अनन्या पाठं लिखति। अग्रे? अनन्या संस्कृतं लिखति। बहु सम्यक्। उत्तमम्। अनन्या खतं लिखति। खतं तत्र अस्ति पत्रं। वदतु पुनः। अनन्या पत्रं लिखति। अनन्या निबन्धं लिखति। बहु सम्यक्। एतद् अनन्या करोति, लिखति, खादति, धावति, हसति, वदति, अस्ति। एतत् सर्वमस्ति वर्तमानकालः। श्वः अनन्या किं किं करिष्यति? अधुना सा
पाठं लिखति, मंदिरं गच्छति, फलं खादति, उद्याने धावति, गृहे क्रीडति। किंतु श्वः अर्थात भविष्यकाले श्वः अनन्या किं किं करिष्यति? श्वः अनन्या मन्दिरं गमिष्यति। गमिष्यति। सम्यक्। पश्यन्तु, इदानीं वयं पठितवन्तः, इदानीं राइट नौ वयं पठितवन्तः, इदानीम् अनन्या भोजनं खादति। श्वः अनन्या श्वः भोजनं खादिष्यति। इदानीम् अनन्या उद्याने धावति, इदानीं, किन्तु श्वः धाविष्यति। इदानीम् अनन्या कवितां लिखति। परश्वः अथवा प्रपरश्वः अनन्या कथां लेखिष्यति। स्पष्टम्? एषः अस्ति भविष्यकालः। स्पष्टम्? तर्हि करिष्यति, करोति, करिष्यति, लिखति, लेखिष्यति, गच्छति, गमिष्यति, खादति, खादिष्यति, धावति, धाविष्यति, क्रीडति, क्रीडिष्यति। एवं भविष्यकालः अस्ति। अस्तु, तर्हि अग्रे गच्छामः। एकनिमिषम्। आंचल ठाकुर। यस मैम। आम महोदय। हाँ, भवती पठतु। गच्छति इति वर्तमानकाले अस्ति, भविष्यकाले किं रूपं भवति? गमिष्यति। एवं पठतु। गच्छति, गमिष्यति। अग्रे पठतु। आगच्छति, आगमिष्यति, पठति, पठिष्यति, लिखति, लेखिष्यति, लेखिष्यति न लेखिष्यति, आगमिष्यति, यतिष्यति अस्ति। हाँ, खादिष्यति, खादिष्यति, पिबति, पास्यति, हसिष्यति, क्रीडति, क्रीडिष्यति, पश्यति, दृश्यति, वदति, वदिष्यति, धावति, धाविष्यति, करोति, करिष्यति, उत्तिष्ठति, उत्तिष्ठति, उत्तिष्ठति। वदतु आंचल। उत्तिष्ठति, उत्तिष्ठति, उत्थास्यति, उपविशति, उपवेश्यति, न उत्थास्यति वदतु। उत्तिष्ठति, उत्थास्यति। सम्यक्। उपविशति, उपवेक्ष्यति, उपवेक्ष्यति। सम्यक्। अत्र अधुना इदानीम् अनन्तरं श्वः इति चिन्तयामः। प्रथमेशः अस्ति। इदानीं प्रथमेशः किं करोति? इदानीं प्रथमेशः मन्दिरं गच्छति। इदानीं मन्दिरं गच्छति। परश्वः प्रथमेशः महाविद्यालयं गमिष्यति। स्पष्टम्? कबीरः गृहम् आगच्छति। इदानीं गृहम् आगच्छति। श्वः गृहम् आगमिष्यति। स्पष्टम्? इदानीं पूजा पाठं पठति। परश्वः पूजा पाठं पठिष्यति। स्पष्टं वा? अस्ति वा स्पष्टं? आं महोदय। पाठानि कुर्वन्तु तर्हि। हाँ, वदन्तु। कः वदति? अत्र एकं बालकः श्वः पाठं पठिष्यति। बहु सम्यक्। बालकः श्वः पाठं पठिष्यति। अत्र
खादति खादिष्यति, बालकः इदानीं फलं खादति, श्वः खादिष्यति। किंतु सर्वत्र इष्यति इष्यति अस्ति, सब जगह इष्यति इष्यति दिखता है। गमिष्यति, पठिष्यति, आगमिष्यति, खादिष्यति, हसिष्यति, क्रीडिष्यति, वदिष्यति, करिष्यति। लेकिन कुछ ही ऐसी क्रियापद है जहाँ पे भविष्य काल के रूप इष्यति नहीं लग रहा है, जैसे पिबति पास्यति, पश्यति द्रक्ष्यति। द्रक्ष्यति। इदानीं छात्रः संगणकं पश्यति। इदानीं छात्रः संगणकं पश्यति, श्वः पुस्तकं द्रक्ष्यति। श्वः स्पष्टं वा? तर्हि द्रक्ष्यति, उत्तिष्ठति, उत्थास्यति। प्रतिदिनं कबीरः 8 उत्तिष्ठति। कबीरः प्रतिदिनम् 8 उत्तिष्ठति, किन्तु श्वः कबीरः 5 प्रातः 5 उत्थास्यति। श्वः उत्थास्यति, श्वः उत्तिष्ठति न, श्वः उत्थास्यति। स्पष्टं वा? एवं भविष्यकालः अस्ति। इदानीं बालकः जलं पिबति। इदानीं बालः जलं पिबति, सायंकाले दुग्धं पास्यति। सायंकाले दुग्धं पास्यति। पिबति पिबिष्यति नहीं होगा। स्पष्टम? पिबति पास्यति ये विशिष्ट धातु ही है जिनके ऐसे रूप होते हैं, अदरवाइज मोस्टली धातुओं को इष्यति इष्यति लगता है। स्पष्टम? वर्तमान काले केवलम ति, भविष्य काले इष्यति। जैसे गच्छति, लेकिन यहाँ पे गमिष्यति, पठति पठिष्यति, लिखति लिखिष्यति, खादति खादिष्यति, एवं रूपं भवति। अस्तु, एक्सेप्शनल केसेस सर्वत्र भवन्ति, तथैव अत्र सर्वेषु बहुषु धातुषु अपि वयं द्रष्टुं शक्नुमः। पिबति पास्यति, एतत् स्मरणे स्थापयन्तु अथवा लिखन्तु। तर्हि श्वः भवन्तः किं किं करिष्यन्ति एतद् आधारेण वदन्तु। श्वः अहं धाविष्यामि। बहु सम्यक्, बहु समीचीनम्। श्वः किं किं करिष्यन्ति सर्वे वदन्तु। श्वः अहं मन्दिरे गमिष्यति। अहं गमिष्यति न आगच्छति, अहं गमिष्यामि, किन्तु श्वः रामेश्वरः मन्दिरं गमिष्यति। परश्वः अहं पाठं पठिष्यामि। अहम के साथ मी आएगा। हाँ, यथा वर्तमान काले अहम पठामि, अहम वदामि। पहले आप दूसरों के लिए सेंटेंस बनाओ, बाद में खुद के लिए। माता किं किं करिष्यति, भ्राता श्वः किं किं करिष्यति, भगिनी श्वः किं किं करिष्यति, पिता श्वः किं किं करिष्यति इति वदन्तु, वाक्यानि कुर्वन्तु। प्रथमेश श्वः संस्कृतं पठिष्यति। बहु सम्यक्, बहु उत्तमम्। अग्रे समाप्तं वा? शीघ्रं वदन्तु। श्वः मम भगिनी मार्गे धाविष्यति, सा पाकं करिष्यति। मम माता श्वः पाकं करिष्यति। मम भ्राता प्रातः उत्थास्यति, श्वः प्रातः उत्थास्यति। मम जनकस्य कार्यालये गमिष्यति। मम जनकस्य कार्यालये कः गमिष्यति?
कार्यालये गमिष्यति। कार्यालयं कार्यालयम, मैंने बताया ना, जहाँ जाना है गम धातु योगे द्वितीया विभक्ति भवति। यं जहाँ जाना है, जाएंगे, जाकर आए, सब जगह विधि लगा दो। अस्तु, तर्हि सम्यक् स्मरन्तु। कुत्र गमिष्यति? श्वः मम जनकः कार्यालयं गमिष्यति। जनकस्य कार्यालयं मम भ्राता गमिष्यति इति आगच्छति, किन्तु जनकस्य कार्यालयं गमिष्यति इति रूपं न भवति। श्वः मम जनकः कार्यालयं गमिष्यति। अग्रे वदन्तु। हाँ, शीघ्रं। मम विद्यालयम् इष्यति। हाँ, खिलेश, खिलेश अस्ति? खिलेश गौतम? मैम हाँ, भवतः गृहे कति जनाः सन्ति? मम गृहे 4 जनाः सन्ति। हाँ, नामानि वदतु। नाम किं? मम जनकस्य नाम खेमराजः, मम जननी नाम जनन्याः? मम जननी नाम जनन्याः नाम वर्षा, मम भ्राता नाम रोहितः। हाँ, मम अग्रजः अस्ति वा अनुजः? बड़ा है छोटा भाई? अग्रज। अग्रजस्य नाम, मम अग्रजस्य नाम किमस्ति? रोहितः। हाँ, रोहितः श्वः किं किं करिष्यति इति वदतु। रोहितः श्वः गृहकार्यं करिष्यति। सम्यक्, समीचीनम्। इतोपि सः किं किं करिष्यति? रोहितः श्वः उद्यानं गमिष्यति। बहु समीचीनम्। रोहितः श्वः ईश्वरं गमिष्यति न आगच्छति, नंस्यति इति आगच्छति, किन्तु भवतः प्रयत्नः उत्तमः। सम्यक्। नेहा शर्मा? आं महोदय। हाँ, भवत्याः गृहे कति जनाः सन्ति? मैम आवाज नहीं की। भवत्याः नेटवर्क इशू अस्ति प्रायः। मेघा पाटिल, मेघा अस्ति वा? अस्तु, चिन्ता नास्ति। श्वः गृहजनाः किं किं करिष्यन्ति, मम माता किं करिष्यति, पिता किं करिष्यति, ये सब आपको लिखना है। सबसे पहले तो सोचना है। सर्वप्रथमं चिन्तयन्तु, माता श्वः किं किं करिष्यति, पिता किं किं करिष्यति, भ्राता किं किं करिष्यति। न्यूनातिन्यूनं 10 वाक्यानि लिखन्तु। अस्तु, तर्हि अद्य वयं भविष्यकालं पठामः। अग्रे अस्ति, अत्र यथा गच्छामि, वदामि, पठामि इति वर्तमानकालः भवति। अत्र अधुना पश्यन्तु, गच्छामि, अहं कुत्र कुत्र गच्छामि? अहं मन्दिरं गच्छामि, अहम् उद्यानं गच्छामि। तर्हि गच्छामि इति वर्तमानकालः, गमिष्यामि इति भविष्यकालः। इदानीम् अहं संस्कृतं वदामि। इदानीम् अहं संस्कृतं वदामि। अनन्तरं मम पुत्री संस्कृतं वदिष्यति। अहं संस्कृतं वदामि, मम पुत्री संस्कृतं वदिष्यति। स्पष्टम्? एवं भवन्तः अपि वाक्यानि कुर्वन्तु, चिन्तयन्तु। श्वः अहं कोरोना कार्यालयं गमिष्यामि। सम्यक्। अग्रे। श्वः अहं दूरदर्शनं पश्यामि। द्रक्ष्यामि। द्रक्ष्यामि। समीचीनं।
अग्रे अहं परश्वः पत्रं पत्रं पठिष्यामि। सम्यक्। इतोपि श्वः अहम् अहं आङ्ग्लं संस्कृतं पास्यामि। पठिष्यामि। हा? अहम् अहं विनोदमालिकां दृष्ट्वा हसिष्यामि। अहं विनोदमालिकां द्रक्ष्यामि अनन्तरं हसिष्यामि। उद्याने अहं क्रीडिष्यामि। परश्वः अहं कोकोनट वाटर पायस्यामि। जलम किञ्चित् तिष्ठन्तु, जलं पिबामि। जलम तावद् वाक्यानि कुर्वन्तु। श्वः अहं जुपिटर विद्यालयं गमिष्यामि। अस्तु, विना संकोचम वाक्यानि कुर्वन्तु। आप जितने सेंटेंसेस बनाएंगे, वाक्य बनाएंगे, आपकी तो पढ़ाई होती ही है, लेकिन आपके साथ दूसरों की भी पढ़ाई होती है। अतः स्वयं अपि पठामः, अन्यान् अपि पाठयामः। अतः यथाशक्यम अधिकानि वाक्यानि वदन्तु। बाकी किसी को आए ना आए, मुझे तो सेंटेंस बनाना आना ही चाहिए। और जो हेजिटेट होता है वो जिंदगी में कुछ भी नहीं पढ़ पाता, ये ध्यान में रखना। तरी विना संकोचम पठन्तु। किसी को भी कुछ भी नहीं आता है ना, तो फिर डर किस बात का है? अतः साक्षात् वक्तव्यम्। हाँ, अस्तु, वदन्तु। श्वः अहं किं किं करिष्यामि इति चिन्तयन्तु। श्वः अहं प्रातःकाले शीघ्रम् उत्थास्यामि। अनन्तरम् अहं प्राङ्गणे उपवेक्ष्यामि, वर्तमानपत्रं पठिष्यामि। अनन्तरम् अहं स्नानार्थं गमिष्यामि। अनन्तरम् अहम् अल्पाहारं खादिष्यामि। अनन्तरं जलं पास्यामि। अनन्तरम् अहं स्वयं पाकं करिष्यामि। पश्यन्तु, एतादृशानि वाक्यानि स्वयमेव कुर्वन्तु। एतत् मध्ये सुमित् कः अस्ति? सुमित्? किमर्थम् एतत् करोति? वृथा, अयोग्यम्। कौन है सुमित? हाँ, अस्तु। श्वः मम दिनचर्या, श्वस्तनस्य मम दिनचर्या। श्वः अहं किं किं करिष्यामि, ये आज आपके लिए पढ़ाई है। मैं कल क्या क्या करूँगा। अहं गमिष्यामि, आगमिष्यामि, पठिष्यामि, वदिष्यामि, खादिष्यामि, किं किम्। अहं लेखं लेखिष्यामि। स्पष्टं? वाक्यानि कुर्वन्तु। कः करोति? दीक्षिता वाक्यानि करोतु। अहं पत्रं लिखिष्यामि। हाँ, इतोपि? और अहं पाठं पठिष्यामि। सम्यक्। शीघ्रं कुर्वन्तु। अहम् अध्ययनं करोमि। अहम् उद्यानं अध्ययनं क्रीडिष्यामि। करिष्यामि। हाँ, किं? अध्ययनं करिष्यामि। सम्यक्। अस्तु, अधुना एतदेव वाक्यम अभी हम लोगों ने दो सेंटेंस का बनाया, इसको थोड़ा बड़ा बनाएंगे। किंचित दीर्घं करिष्यामः। श्वः प्रातः 8 वादने अहम् उत्थास्यामि। श्वः 11 वादने अहं पाठं पठिष्यामि। श्वः सपाद 12 वादने अहं भोजनं करिष्यामि। श्वः
गुरुवासरे वा श्वः सोमवासरे एकवादने अहं संस्कृतं वदिष्यामि। श्वः त्रिवादने अहं चित्रपटं द्रक्ष्यामि। एवं स्वयमेव लघुवाक्यं किञ्चित् दीर्घं कुर्वन्तु। वदन्तु शीघ्रं। श्वः कदा किं किं करिष्यति? वदन्तु शीघ्रं। श्वः अहं सार्धसप्तवादने मैम आवाज आ रहा है क्या? आमां श्रूयते भवतः। वदतु। अहं सार्धसप्तवादने उत्थास्यामि। बहु समीचीनं प्रथमे। श्वः सार्ध अष्टवादने क्रीडिष्यामि। समीचीनम्। अग्रे। सम्यक्, बहु उत्तमम्। अहं परश्वः सप्तवादने पाठ पठिष्यामि। पाठ न पठतु, पाठं पठिष्यामि। बहु समीचीनं, बहु सम्यक्। नववादने अहं परश्वः नववादने भोजन खादिष्यामि। भोजनं खादिष्यामि। बहु उत्तमं, बहु सम्यक्, उत्तमम्। अधुना कः करोति? अहं परश्वः दशवादने निद्रामि। निद्रास्यामि इति आगच्छति। निद्रास्यामि। बहु समीचीनं, बहु उत्तमम्। अस्तु, अधुना वदतु। वा अत्र वदतु। श्वः प्रातः 6 वादने अहम् उद्यानं गमिष्यामि। बहु सम्यक्। श्वः अहं शनिवासरे एकवादने आपणे गमिष्यामि। आपणे न गमिष्यामि। दुकान को क्या बोलते? आपणम्। आपणं गमिष्यामि। सम्यक्। अग्रे। अहं सोमवासरे प्रातः 5 वादने लेखं लेखिष्यामि। बहु सम्यक्, बढ़िया। सर्वे बहु उत्तमम् उत्तराणि ददति। सम्यक्। अहं रविवासरे श्वः 9 वादने गमिष्यामि। पाठशालां गमिष्यामि। बहु समीचीनम्। अस्तु, तर्हि श्वः भवतां कृते एषः अभ्यासः अस्ति। गमिष्यति, गमिष्यामि, वदिष्यामि, पठिष्यामि इति। अर्थात् भविष्यकाल आधारिता दिनचर्या। सर्वे दिनचर्यां श्वः लिखन्तु, अथवा श्वः सर्वे लेखिष्यन्ति, अद्य एव सर्वे लेखिष्यन्ति। अस्तु, अत्र पश्यन्तु, च इति अव्ययमस्ति, किन्तु अत्र पश्यतु करदीपः अस्ति। पठन्तु सम्यक्। करदीपः अस्ति। अनिलकोशः अस्ति। गजः अस्ति। कुक्कुरः अस्ति। व्याघ्रः अस्ति। च अस्ति। च अर्थः एण्ड् इति आगच्छति। संस्कृते वैशिष्ट्यं किं भवति? सर्वदा वयं एण्ड् इति मध्ये योजयामः। और बाघ है और टाइगर है, लेकिन टाइगर और है इति संस्कृतस्य शैली। च इति अन्तिमे भवति। स्पष्टम्? करदीपः, अनिलकोशः, गजः, कुक्कुरः, व्याघ्रः च अस्ति। मैम एंड को बोलते हैं या और? एंड एंड अर्थात च। यथा मम समीपे चषकः अस्ति,
लेखनी अस्ति, मापिका च अस्ति। स्पष्टं? च अस्ति इति आगच्छति। आं महोदय। हाँ, तथैव मम गृहे दूरदर्शनं, सुखासनम् अर्थात सोफा, सुखासनं, चषकाः, स्थालिकाः च सन्ति। स्पष्टम्? एवं स्यूते किं किम् अस्ति? भवतां स्यूते किं किम् अस्ति इति वदन्तु। पुस्तका, मापिका, लेखनी। च अस्ति। एवं च आधारितानि वाक्यानि कुर्वन्तु। मम गृहे मम माता, मम पिता, मम भ्राता च अस्ति। बहु सम्यक्। एवमेव कपाटिकायां किं किम् अस्ति? कपाटिकायाम् आभूषण वस्त्र। एकमेव वस्त्रं भवति वा? वस्त्राणि। कपाटिकायां वस्त्राणि, आभूषणानि च सन्ति। सम्यक्। आभूषणानि च सन्ति। बहु सम्यक्। एवं च इति बहु सरलम् अस्ति। अग्रे गच्छामः। शैत्यमस्ति। अतः, इसीलिए, दैट्स व्हाई, क्योंकि। हाँ, क्योंकि नहीं, इसीलिए इति अर्थः। तर्हि शैत्यमस्ति, अतः स्वेदकं बालकः स्वेदकं धरति। शैत्यमस्ति, अतः स्वेदकं धरति। रुग्णता अस्ति, अतः रुग्णः औषधं खादति। संशयः अस्ति। अरे कस्य ध्वनिः? एवं ध्वनिः यदि भवति स्वयमेव म्यूट कुर्वन्तु। अतः, इसीलिए। संशयः अस्ति, अतः प्रश्नं पृच्छतु। संशयः अस्ति, अतः प्रश्नं पृच्छति। परीक्षा अस्ति, अतः छात्रः अध्ययनं करोति। अर्थं न जानाति, अतः शब्दकोशं पश्यति। स्पष्टं? कोरोना अस्ति, अतः बहिः न गच्छति। तर्हि अत्र भवन्तः चिन्तयन्तु। कबीर अस्ति? कबीरः कबीरः सम्प्रति रमजान अस्ति, अतः भवान् किं किं करोति इति वदतु। रमजान अस्ति, अतः रोजा करोमि। वदतु। रमजान अस्ति, अतः इसीलिए क्या क्या करते हैं? अतः रोजा करोमि। रोजा करोमि। और किम किम करोति? शीर खुरमा पठामि। सम्यक्। रमजान अस्ति, अतः पठामि। चिन्ता नास्ति, सम्यक्। खीर कुर्मां खादामि। रमजान अस्ति, अतः खीर कुर्मां खादामि। अग्रे। तर्हि एवमेव नवरात्रि अस्ति, अतः अहं पूजां करोमि। गरबां नृत्यामि। बहु समीचीनम्। तर्हि एवं अतः वाक्यानि कुर्वन्तु। आरोग्यः स्वस्थ अस्ति, अतः योगासन करोमि। सम्यक्। आरोग्यं सम्यक् अस्ति, अतः योगासनं करोमि। अग्रे। अतः अस्तु।
परीक्षा अस्ति तदा सर्वे किं किं कुर्वन्ति वदन्तु। परीक्षा अस्ति अतः अध्ययनं करोमि अध्ययनं करोमि। परीक्षा अस्ति अतः अधिकं खादामि। रिविजन करोमि। परीक्षा अस्ति अतः आदेशं ददामि। अम्ब जलमानयतु, अम्ब भोजनं ददातु। परीक्षा अस्ति अतः अहम् आदेशं ददामि। अस्ति खलु? परीक्षा अस्ति अतः चिन्तं करोति। चिन्तनं करोमि अथवा करोति। परीक्षा अस्ति अतः किञ्चित् जुगाड़ करोमि। अस्ति खलु? न महोदय। न, बहु सम्यक्, समीचीनम्, उत्तमं। तर्हि परीक्षा अस्ति अतः किं किं करोति? अस्तु, संस्कृतवर्गः अस्ति अतः 12 वादने अहम् आगच्छामि। संस्कृतवर्गः अस्ति अतः अहं संस्कृतं वदामि। एवम् अस्ति। तर्हि आयुर्वेदः अस्ति अतः किं किम् अस्ति वदन्तु। जड़ीबूटी अस्ति। आयुर्वेदः अस्ति अतः औषधज्ञानं जानामि। आयुर्वेदः अस्ति अतः आयुर्वेदः उत्तमः अस्ति अतः संपूर्णं विश्वम् आयुर्वेदस्य पठनं करोति। स्पष्टं? तर्हि एवमेव चिन्तयन्तु। गृहे पूजा अस्ति अतः अहं किं किं करोमि। गृहे पूजा अस्ति। पूजा नाम किञ्चित् कापि बालिका न, पूजा अर्थात् सत्यनारायण पूजा अथवा आलमस्य गृहे का पूजा भवति अहं तु न जानामि, किन्तु पूजा धार्मिकं कार्यं यत्किमपि अस्ति तत्र पूजा इति सामान्य नाम। तर्हि पूजा अस्ति अतः अहं फलम् आनयामि। पूजा अस्ति अतः गृहं स्वच्छं करोमि। भवन्तः किं किं कुर्वन्ति? गृहे पूजा अस्ति अतः किं किं कुर्वन्ति? पुष्पम् आनामि। बहु सम्यक्, वाक्यं करोतु अधुना। गृहे पूजा अस्ति अतः अहं पुष्पम् आनामि। पुष्पमालां करोमि। घरे पूजा अस्ति अतः अहं प्रातः स्नानं करोमि। बहु सम्यक्। घरे इति न, गृहे इति वदतु। सम्यक्। तर्हि गृहे पूजा अस्ति अतः अहं प्रातः शीघ्रम् उत्तिष्ठामि, स्नानं करोमि। एवम् अस्ति। अतः श्वः भवतां कृते एतत् सर्वम् अतः, क्योंकि हम लोग क्योंकि बहुत रीजन देते हैं। बुभुक्षा अस्ति अतः किं किं कुर्वन्ति वदन्तु। बुभुक्षा भूक्। वदन्तु। बुभुक्षा अस्ति अतः अहं फलं खादति। बुभुक्षा अस्ति अतः बालकः फलं खादति, अहं फलं खादामि। वदन्तु। बुभुक्षा अस्ति अतः किं किं कुर्वन्ति सर्वे? विभुक्षा अस्ति अतः स्वयंपाक करोमि। स्वयं पाकं करोमि। विभुक्षा न, बुभुक्षा, बुभुक्षा इति उच्चारणम्। बुभुक्षा। पिपासा अस्ति, पिपासा अस्ति तर्हि किं कुर्वन्ति? पिपासा अस्ति अतः जलं पिबामि। पिपासा प्यास। पिपासा अस्ति अतः जलं पिबामि। सम्यक्। अग्रे। पिपासा अस्ति अतः रसः पिबाति। पिबामि। धनम् अस्ति अतः
अहं चित्रपटं पश्यामि, धनमस्ति अतः नूतनवस्त्रं क्रीणामि। एवं धनमस्ति अतः भवन्तः किं किं कुर्वन्ति? किमपि न करिष्यन्ति? वा वा छात्राः एते सर्वे। धनमस्ति अतः आइसक्रीम खादामि, धनमस्ति अतः पिज्जाम आह्वयामि, आह्वयामि यानी बुलाता हूँ या बुलाती हूँ। हाँ, वाक्यं वदन्तु। धनमस्ति अतः, पैसा है इसीलिए, अतः इसीलिए। वदन्तु शीघ्रम्। अहं प्रियं शिक्षिका कल्याणी महोदया अस्ति अतः क्लास करोमि। ओहो, धन्यवादः। अहं न आगच्छति, तत्र मम प्रिय शिक्षिका इति आगच्छति। धन्यवादः। अस्तु, तर्हि उत्तमम्। अधुना किञ्चित् पुनः अग्रे गच्छामः। अत्र पश्यन्तु, धनमस्ति अतः दानं करोतु। अत्र वयं किमपि वक्तुं शक्नुमः। दानं करोमि, साहाय्यं करोमि, वस्त्रं क्रीणामि। धनमस्ति अतः वा करोतु, आज्ञां दातुं तु वयं सर्वे सिद्धाः। धनमस्ति अतः दानं करोतु, धनमस्ति अतः साहाय्यं करोतु, धनमस्ति अतः वस्त्रं क्रीणातु वा वस्त्रं क्रीणामि, किमपि वक्तुं शक्यते। एवं अतः। अस्तु, अग्रे गच्छामः। ज्वरः अस्ति अतः किं किं करोतु? ज्वरः अस्ति अतः औषधं पिबति, अतः औषधं पिबमि। स्वीकरोतु वा पिबतु। मैम वो क्रीणामि मतलब क्या? हाँ, टू खरीदना। परचेस। खरीदना। हाँ, टू परचेस, खरीदना। ज्वरः अस्ति अतः उष्णजलं पिबतु। भवन्तः डॉक्टर्स खलु, वैद्याः सर्वे। तर्हि इतः परम अतः, ये आपके लिए बहुत बार आने वाला वर्ड है। यानी क्लास के बाद भी। ज्वरः अस्ति अतः औषधं स्वीकरोतु। कासः अस्ति, कल्याणी महोदये भवत्याः बहु कासः अस्ति। कासः अर्थात् खांसी। कासः अस्ति अतः भवती औषधं स्वीकरोतु। अतः औषधं स्वीकरोतु। कासः अस्ति अतः मधु पिबतु। कासः अस्ति अतः उष्णजलं पिबतु। कासः अस्ति अतः अधिकं न वदतु। एवं भवन्तः अपि वाक्यानि कुर्वन्तु। हाँ, अभ्यासरूपेण एतदस्ति। एतस्य स्क्रीनशॉट स्वीकुर्वन्तु। स्क्रीनशॉट सर्वे स्वीकुर्वन्तु। श्वः एतत् सर्वं भवन्तः मां वदिष्यन्ति। बुभुक्षा अस्ति अतः फलं खादामि, खादिष्यामि, किमपि वदन्तु, अथवा खादतु अपि वदन्तु, चिंता नास्ति। हमने पढ़ा है, वर्तमान काल पढ़ा है, आज्ञार्थ पढ़ा है और भविष्य काल पढ़ा है। वस्त्रं मलिनमस्ति अतः क्षालयामि वा क्षालयति, माता क्षालयति। अस्तु, तर्हि एतद् दृष्ट्वा भवन्तः वाक्यानि लिखित्वा श्वः आनयन्तु। अधुना एतस्य अपि स्क्रीनशॉट स्वीकुर्वन्तु। अतः योजयित्वा स्क्रीनशॉट एतस्य। अतः ज्वरः अस्ति अतः, अवकाशः अस्ति अतः, विवाहः अस्ति अतः। अस्तु, अग्रे गच्छामः। अस्तु, तर्हि नूतनं पठितुं समयः नास्ति अद्य किञ्चित्। हाँ, सिंहः वाटिकायां निवसति वा?
सिंहः वाटिका उद्याने निवसति वा वसति वा? No. न। सिंहः गृहे वसति किम्? वनम वसति। वनं न वसति, वने वसति। सिंहः नदीतीरे वसति वा? न। सिंहः वने वसति वा? आम्। हाँ, सिंहः वने एव वसति। वने एव वसति, अन्यत्र कुत्रापि न वसति। वने एव, वन में ही एवं एव अर्थः अस्ति। सिंहः वने एव वसति। अग्रे सिंहः खादति, रोटिकां खादति किम्? सिंहः तृणं खादति किम्? सिंहः धान्यं खादति किम्? सिंहः मृगं खादति किम्? मृग एव खादति। सिंहः मृगम् एव खादति एव। वयमपि स्वस्य विषये अहं संस्कृतम् एव वदामि। अहं गृहे एव वसामि। अहं भोजनम् एव करोमि, अन्यत् किमपि न खादामि। अहं भोजनमेव करोमि। अहं जलमेव पिबामि। अद्य मम व्रतम् अस्ति, अहं फलम् एव खादामि। मैम हाँ, एव क्या बताता है? एव क्यों लगा रहे? ही, मैं फल ही खाती हूँ। अच्छा। हाँ, तर्हि अत्र पश्यन्तु। अत्र दीक्षिता अस्ति। दीक्षिता कुलकर्णी अस्ति वा? न। दीक्षिता गाडगे अस्ति वा? दीक्षिता मोटवानी अस्ति वा? आम् महोदय। आम्, एषा दीक्षिता मोटवानी एव अस्ति। गाडगे नास्ति, कुलकर्णी नास्ति, दीक्षिता मोटवानी एव अस्ति। सम्यक्, समीचीनम्। एवं भवन्तः अपि चिन्तयन्तु। एव मैं यही करता हूँ। अहं खीर खुर्माम् एव खादामि, अन्यत् किमपि न खादामि। अत्र अस्ति खलु, सीफा अस्ति वा? सीफा नास्ति। आलं किं खादति? तर्हि आलं खीर खुर्माम् एव खादति। क्षितिजा पिज्जाम् एव खादति। सा पराठां न खादति, रोटिकां न खादति, पिज्जाम् एव खादति। उदाहरणार्थम् अस्ति। क्षितिजा अस्तु। हाँ महोदय। अस्तु, तर्हि एव अर्थः स्पष्टः। तर्हि एव उपरि अपि वाक्यानि चिन्तयन्तु। अधुना भवतां स्तरः चिन्तनस्तरः अस्ति। अभी आप सभी ने संस्कृत में सोचना ही चाहिए। अस्तु, अधुना समापयामि। अत्र एव समापनं करोमि। 1:00 अभवत्, अतः वर्गस्य समापनं करोमि। अहम् शान्तिमन्त्रेण एव समापनं करोमि। भवन्तः अपि शान्तिमन्त्रम् एव वदन्तु। सर्वे भवन्तु सुखिनः। सर्वे भवन्तु सुखिनः। भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु। सर्वे भद्राणि पश्यन्तु। मा कश्चित् दुःखभाग् भवेत्।
भाग भवे शांति शांति शांति। ॐ शान्ति शान्तिः वयं श्वः एव मिलामः। अस्तु आं महोदय। महोदय सर्वेभ्यः पूर्ण विरामम्। थैंक यू मैम। धन्यवादाः। धन्यवाद मैम। So everyone can hear me? Yes, ma'am. Yes. Yes, ma'am. Now it's time of our lunch break. Okay? Yes. Yeah. Yes. We will meet at a sharp 1:55. Okay? 1:55 Okay, p.m. ma'am. Okay, ma'am.